स्वस्त्यात्रेयं नारायणाय परिपूर्णगुणार्णवाय विश्वोदयस्थितिलयो नीतिप्रदाय ज्ञानप्र अश्वत्थनारायणस्य विवाहाङ्गभूता स्वीकृत देवार्थं स्वीकृता मया वरावलोकन विधौ प्रलिनाय महते सौभागाय इन्दुर्देवानामुपासख्यमायन् सहस्राधारपवदेवदाय रविस्तवानो अनुदाम पूर्वमगन्य। लक्ष्मी सहित अश्वत्थनारायण रूपी परमात्मा प्रेरणया लक्ष्मी सहित अश्वत्थनारायण रूपी परमात्मा प्रीत्या परमत्व तेज। ఓం బ్రహ్మణే నమః। अनेन హిరణ్యగర్భగర్భం पूजा सावधान श्रीलक्ष्मीनारायण ध्यान सावधान तदेव लक्ष्मी सहित अश्वत्थनारायण विवाह लग्न सुलग्नता सिद्धिरस्तु। కన్యాదాన सुलग्नता सिद्धिरस्तु। ముహూర్త అక్కడ నమస్కారం పడబట్లే ఆశీర్వాదంలే మాతృదేవో భవ పితృదేవో భవ అలే బోలా। तारणाय च कन्यातारयतो पुण्यं वर्पदां शिवा आपस्सन्तो पुत्रपौत्रविवर्धिनी धर्मे च अर्थे च कामे च नातिचरितव्या त्वया इयं कन्या। तावेव विवाहावहै सम्प्रियौ रोजिष्णु सुमनस्यमानौ जीवेतनायतो अभिदिश्य पृतन्यतः। भूषणं नु वामदेवो पूषाग्निस्तृष्टपो विवाह प्रदान राजहोमे विनियोगः पोषणं नु देवान्विन्दावहै बहूं ते सन्तु जरदष्टयः रायस्पोषाय त्रिपदी भव सा मामनुव्रता भव। ಏನು ಧನ್ಯಳೋ ಲಕುಮಿ ಎಂಥ ಮಾನ್ಯಳೋ ಛತ್ರ ಚಾಮರ ವ್ಯಸನ। माङ्गल्यसूत्रधारणकालः सुमुहूर्तोऽस्तु। ब्रह्माण्डं वरमन्दिरं सुरगणाः यस्य प्रभो सेवकाः सत्रैलोक्यकुटुम्बपालनम् एकादशफलं दीर्घमायुः श्रीवर्चस्वमायुष्यमारोग्यमाविनाक्षोपमानं महीयते। कालः सुमुहूर्तोऽस्तु। भवन्तो ब्रुवन्तो माङ्गल्यधारणकालः सुमुहूर्तोऽस्तु। धर्मपत्नी पतिव्रता बहु जनयत्रः पुत्राणि मातु। గోవిందాన్ని గోవింద గోవిందాన్ని గోవింద గోవిందాన్ని గోవింద। నమో తుంగ లక్ష్మి। वैश्वानरो वसुरक्ष्यस्वस्तये देवावत्वं हासः स्वस्ति मित्रा वरुणा स्वस्तिपत्ये रेवति स्वस्ति न एवदानाम् असुरघ्नमिन्द्रासकं समत्वो बृहद्गजो नामाभिहारोहेम अम्भोभुजामर्गिनाथं वयं च स्वस्त्यात्रेयं अनाथा यथार्क्ष्यं प्रयादवाणिशरणं प्रपद्ये त्वद्यतं बाधे शुभायं नो अस्तु। ॐ स्वादिष्ठयावदिष्ठया भवत्वसो मदारहय पातावे दुदः स्वच्छोहा विश्वजर्षणि लभ्यो निमयोदं गुणासरस्तमासादत वरिवो धाता नो भव मंहितो वृत्रहन्तामः परशिराधो मघोनाम् अभ्यर्डमहानां देवानां गीतिमन्धास अभिवाच मुदश्रवाः स्वामच्चाचरामसिदधिदत्तं दिवे दिवे इन्दोत्वेन सर्वेभ्यो वै नमो नमः। नमः सदसे सदसस्पतये नमो देवेभ्यः नमो ब्राह्मणेभ्यः। नारायणाय परिपूर्णगुणार्णवाय विश्वोदयस्थितिलयो नीतिप्रदाय ज्ञानप्रदाय विबुधासुरसौख्यदुःखसत्कारणाय विदताय नमो नमस्ते। यो विप्रलम्बयुपरीतमतिप्रभूतवादा निरस्य कृतवान् भुवि तत्त्ववादं सर्वेश्वरो हरिरति प्रतिपादयन्तम् आनन्दतीर्थमनिवर्यमहन्नमार्मि प्रणवस्य परब्रह्मर्षिः देवी गायत्रे छन्दः रूपी परमात्मा प्रेरणया श्रीलक्ष्मी समेत अश्वत्थनारायण रूपी परमात्मा प्रेरणया अश्वत्थनारायण रूपी परमात्मा प्रीत्यर्थम् अश्वत्थनारायणस्य विवाहाङ्गभूता लिम्बकन्या काश्यप अवसार त्रयाऋषय प्रवरान्विता काश्यप गोत्रोद्भवाय शिवस्य प्रपौत्राय नारायणस्य पौत्राय ब्रह्मणः पुत्राय अश्वत्थशर्मणे वराय श्री अश्वत्थनारायण शर्मणे वराय श्रीधररूपाय श्रीमद्रक्षाक आश्वलायन सूत्रान्वित काश्यप अवसार नैतृव त्रयाऋषि प्रवरान्वित काश्यप गोत्रोद्भवां काश्यपस्य प्रपौत्रीं विरिञ्चेः प्रपौत्रीं ब्रह्मणः पुत्रीं निम्बाकन्यानाम्नीं श्रीरूपां लोककल्याणार्थं इमां कन्यां ज्योतिर्विदादिष्टे ಮೆಲ್ಲ ಜಾರೋಲೆ ವಾಚಾ ಸಂಪ್ರದದೆ ನಿಶ್ಚಿತಾ ಭವಂತು ಧ್ರುವಾದ್ಯೋ ಧ್ರುವ ಪೃಥಿವೀ ಧ್ರುವ ಸಪರ್ವತಾ ಇಮೆ ಧ್ರುವಂ ವಿಶ್ವಮಿದಂ ಜಗತ್ ಧ್ರುವೋ ರಾಜಾ ಆಮಿಷಾ ವಯಂ ಧ್ರುವಂತೆ ರಾಜಾ ವರುಣೋ ಧ್ರುವಂ ದೇವೋ ಬೃಹಸ್ಪತಿಃ ಧ್ರುವಂತ ಇಂದ್ರಶ್ಚಾಗ್ನಿಶ್ಚ ರಾಷ್ಟ್ರಂ ಧಾರಯತಾಂ ಧ್ರುವಂ ಶಿವಸ ವಾಚಾ ದತ್ತಾ. मया कन्या पुत्रार्थं स्वीकृत देवार्थं स्वीकृता मया वरावलोकन विधौ निश्चितत्वं सुखी भव। पण देवेन्द्राणि नमस्तुभ्यं देवेन्द्र प्रियवामिनि विवाहं भाग्यम् आरोग्यं पुत्रलाभं च देहि मे। ఓం హింకృణ్వదేవ శంకరన్వతేవ సుపత్నేవ సోనాం వత్సమిచ్చందేవ యామాన ప్రళినాయ మహతే సౌభాగాయ ఇందుర్దేవానాముపాసఖ్యమాయం సహస్రాధార పవదేవదాయ రవిస్తవాను అనుదామ పూర్వమగన్నింద్రం మహతే సౌభాగాయ అస్య వేపక్షుపద ప్రత్యేతస్యేంద్ర సోమస్య వరదా సురస్య సతశ్చిరామనా సామాదయస్వార్వాచీనో రేవతే సౌభాగాయ ృతాతులుప్తం మధోమస్తు వరణం ధనం జయం ధరుణం ధారయిష్ణు రణక్సపత్నాదతారాం చ కృణ్వతారో హమాం హతే సౌభాగాయ. వాగ్దానకాలే సుముహూర్తోస్మితి భవంతో బ్రువంతో. వాగ్దాన కాలే సుముహూర్తోస్తు. ಹೇಳಿ, ಎಲ್ಲರೂ ಹೇಳಿ. ವಾಗ್ದಾನ ಕಾಲೇ ಸುಮುಹೂರ್ತವಸ್ಥಿತಿ ಭವಂತೋ ಬ್ರುವಂತು. ವಾಗ್ದಾನ ಕಾಲೇ ಸುಮುಹೂರ್ತವ ಅಶ್ವತ್ಥ ನಾರಾಯಣ ದಂಪತ್ಯೋ ಆಯುರಾರೋಗ್ಯೈಶ್ವರ್ಯ ಸಮಸ್ತ ಭಜನಾನಾಂ ಪ್ರಾಪ್ತಿರಸ್ತು ಇತಿ ಭವಂತೋ ಬ್ರುವಂತು. ಗೋವಿಂದಾನಿ ಗೋವಿಂದ ಗೋವಿಂದ. పూర్వోచ్చరిత ఏమంగుడ విశేషణ విశిష్టాయాం లక్ష్మీ సహిత అశ్వత్థ నారాయణ రూపీ పరమాత్మ ప్రేరణయ. ಸೋದರ ಮಾವಡ ಪಡಂತುಳ್ಳೇರಿ ದೇವಗೋ ವಾಸಿಂಗ ಗಣತೆ ಉತ್ತರಿಯ ವಾರ್ತೆ ಮುಹೂರ್ತಂ ಸರಿಯಾದೆ ದೇವನ ಮಧ್ಯಾಹ್ನ ಬಂಡಂ ಒಳತಂಬರಡು ಪಡತೆ ಮಂತೆಲ್ಲ ಪಡಂತುಳ್ಳೇರಿ ಪುರೋಹಿತನಾಗಲು ದೇವತೆಗಳು ಪೂರ ನಿಗಳು ರಾವಣಿ ಸಮೇತ ಲಗದೆ ಅಂತಲೇ ಒಟ್ಟಿಗೆ ಆಯ್ತು. ಆವತ್ತೆ ಯಾರು ಬೇಜಾರಿದ್ಯಾದೆ? ಹಾ. ಆವು ಬನ್ನೆ ವಾ ಅಲ್ಲೇ ಧ್ರುವಾದ್ಯೋ ಧ್ರುವ ಪೃಥಿವೀ ಧ್ರುವ ಧ್ರುವಾಸಪರ್ವಾತ ಇಮೆ ಧ್ರುವಂ ವಿಶ್ವಮಿದಂ ಜಗದ್ಧ್ರುವೋ ರಾಜಾ ವಿಷಾ ವಯಂ ಧ್ರುವಂತೆ ರಾಜಾ ವರುಣೋ ಧ್ರುವಂತೆ ಬೃಹಸ್ಪತಿಃ ಧ್ರುವಂತ ಇಂದ್ರಶ್ಚ ಅಗ್ನಿಶ್ಚ ರಾಷ್ಟ್ರಂ ಧಾರಯತಾಂ ಧ್ರುವಂ. ಮಧುವರ್ಕ ಪೂಜಾ ಅರ್ಹಯಿಷ್ಯೆ. ನೀವು ಕಡೆ ಬೋಲೆ ಪುರುಷರಾಮಣಿ ಮಧುವರ್ಕ ಅವರು. ದೇವ್ಯದೀತಿರಣರ್ವಣಾಃ ಸ್ವಸ್ತಿ ಪೂಷಾ ಅಸೂರೋ ದಧಾತು ನಃ ಸ್ವಸ್ತಿ ದ್ಯಾವಾ ಪೃಥಿವೀ ಸುಚೇತುನಾ ಸ್ವಸ್ತಯೇ ವಾಯುರುಪಬ್ರವಾಮಹೈ ಸೋಮಂ ಬೃಹಸ್ಪತಿಂ ಸರ್ವಾಗಣಂ ಸ್ವಸ್ತಯೇ ಸ್ವಸ್ತಯ ಆದಿತ್ಯಾಸೋ ಭವಂತು ನಃ ವಿಶ್ವೇ ದೇವಾನೋ ಅದ್ಯ ಸ್ವಸ್ತಯೇ ವೈಶ್ವಾನರೋ ವಸೂರಗ್ನಿಸ್ವಸ್ತಯೇ ದೇವಾ ಆಮಂತ್ರಫಲಸ್ವಸ್ತಯೇ ಸ್ವಸ್ತಿ ನೋ ರುದ್ರಃ ಸ್ವಸ್ತಿ ಮಿತ್ರಾವರುಣ ಸ್ವಸ್ತಿ ಮಧ್ಯೆ ರೇವತಿ ಸ್ವಸ್ತಿ ನ ಇಂದ್ರಶ್ಚಾಗ್ನಿಶ್ಚ ಸ್ವಸ್ತಿ ನೋ ಅಧಿದೇಹುರೆ ಸ್ವಸ್ತಿ ಪಂಥಾಮನೂಚರೇಮ ಸೂರ್ಯ ಚಂದ್ರಮಸಾಮಿಮ ಪುನರ್ದದತಾ ಜಾನತಾ ಸಂಗಾಮೇಮಹಿ ಸ್ವಸ್ತ್ಯಾನಂದಾರ್ಕ್ಷಮರಿಟ್ಟನೇಮಿಂ ಮಹದ್ಭೂತಂ ಮಾಯಸಂ ದೇವತಾನಾಂ. ಸಕಂ ಸಮತ್ಸು ಬೃಹದ್ಯಶೋ ನಾವಾಮಿವಾರುವೇಮ ಸಂಭೋಪಚಾಮಾಕಿಲಾಸಂಗಯಂಚ ಸ್ವಸ್ತ್ಯಾತ್ವೇದಂ ಮನಸಾ ಚತಾರ್ಕ್ಷ್ಯಂ ಪ್ರಜಾತಪಾರಿಶರಣಂ ಪ್ರಪದ್ಯೆ ಸ್ವಸ್ತಿದಂ ಬಾಧೇ ಭಾಗ್ಯಂ ನೋ ಅಸ್ತು. పూర్వోచ్చరిత ఏవం గుణ విశేషణ విశిష్టాయాం శుభపుణ్యతిథౌ అస్మదాదిగురుణాం శ్రీమన్మధ్వాచార్యాణాం వాసుదేవలంకర్షణ ప్రద్యుమ్నా నిరుద్ధ చతుర్మూర్త్యాది అనంత అవతారాత్మక మంగళ్యమూర్తి శ్రీ మధ్వగురు శ్రీ గోపాలకృష్ణ ప్రేరణయ లక్ష్మీ సహిత అశ్వత్థ నారాయణ రూపీ పరమాత్మ ప్రేరణయ లక్ష్మీ సహిత అశ్వత్థ నారాయణ రూపీ పరమాత్మ ప్రీత్యా రూపీ పరమాత్మ ప్రేరణయ. अश्वत्थरूपी अश्वत्थनारायणरूपी परमात्मा प्रीत्यर्थम् अश्वत्थसमीपे आगताय स्नातकाय वराय कन्यादानाङ्गभूतं मधुपर्कं करिष्ये मधुपर्केण अर्पयिष्ये। प्रतिगृह्यतां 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 प्रतिगृह्णामि। विष्टरो विष्टरो विष्टरः अहं वर्ष्मेत्यस्य वामदेवो विष्टरोऽनुष्टुपो विष्टरोपवेशने विनियोगः। अहं वर्ष्म स जातानां विद्युतामिव सूर्यः इदं तमथि तिष्ठामि यो वा कश्चाभिदास्यति। परान्तर्यामि लक्ष्मीनारायणाय इदं ते पाद्यं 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 प्रतिगृह्यतां प्रतिगृह्णामि। परान्तर्यामि लक्ष्मीनारायणाय इदं ते पाद्यम्। ॐ शन्नो देवीरभिष्टाय आपो भवन्तु वीते नः। अस्मिन् राष्ट्रे श्रियमावेशयाम्यतो देवी प्रतिपश्याम्यापः। दक्षिणं पादं यस्मिन् राष्ट्र इन्द्रियं ददामि, सव्यं पादम् अवने यस्मिन् राष्ट्र इन्द्रियं वर्धयामि। पूर्वमन्यम् अपरमन्यं पादमवने निजे देवा राष्ट्रस्य कृत्या अपवस्यावरध्वै अपपादावने जने विषन्तं निर्दहन्तु मे। अर्घ्यम् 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 प्रतिगृह्यतां प्रतिगृह्णामि। वरान्तर्यामि लक्ष्मीनारायणाय इदं ते अर्घ्यम्। आचमनीयम् आचमनीयम् आचमनीयम्। वरान्तर्यामि लक्ष्मीनारायणाय इदम् आचमनीयपात्रम्। अमृतोपस्तरणमसि जुहोमि स्वाहा। मधुपर्को मधुपर्को मधुपर्कः। यत्रेण छन्दसा भक्षयन्तो रुद्रास्त्वा त्रैष्टुभेन छन्दसा भक्षयन्तो आदित्यास्त्वा जागतेन छन्दसा भक्षयन्तो विश्वे त्वा देवा अनुष्टुभेन छन्दसा भक्षयन्तो भूतेभ्यस्त्वा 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 विराजो दोहमशीया वैदोहपद्यायै विराजः। सत्यं यशस्वी अमृतापिधानमसि सत्यं यशस्वी मयि श्रीश्रयताम्। गौः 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 आचार्य गौः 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 प्रतिगृह्यताम्। ಉತ್ತರಿ ಹಾಕಿ ವಾಸಿಂಗ ಕಟ್ಟಡ ಉತ್ತರಿ ಹಾಕಿ ವಿರಾಜೋ ದೋಹೋಸಿ अमृतापिधानमसि सत्यं यशः गौरोत्सर्जने विनियोगः। माता रुद्राणां दुहिता वसूनां तु आदित्यानाम् अमृतस्य नाभिः प्रणवो ओजं जिगिदुषे जना आयमागामना आगामदीनिर्वतिष्ठा। ॐ सृजता ताम्बूलं श्रीकरं भद्रं आया अर्चाद प्रार्चाद प्रियामेधासो अर्चाद ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियम्। आयानेते परायाणे दूर्वा आरोहन्त पुष्पणे तदाच पुण्डरीकाणि समुद्रस्य ग्रहा इमे इमं वस्त्राणि पीवसावसाते इमो रक्षिद्रामृतापोः सर्गाः मनासा देवयन्ताः परमं पवित्रं प्रजापतेः सहजं पुरस्तात् आयुष्यं यजोपवीतं परमस्तुतेजः यजोपवीतं परमं पवित्रं प्रजापतेः सहजं पुरस्तात् आयुष्यं प्रतिमञ्जशुभ्रं यजोपवीतं परमस्तुतेजः यज्ञोपवीतं परमं पवित्रं प्रजापतेः सहजं पुरस्तात् आयुष्यं प्रतिमञ्जशुभ्रं यजोपवीतं परमस्तुतेजः। ओम ब्रह्मणे नमः। अनेन हिरण्यगर्भगर्भं पूजा सात्पुण्यार्थं यतांशं हिरण्यं तुभ्यमहं ಸಂಪ್ರದತೆ ವರದಕ್ಷಿಣಾಂ ಪೂಜಾ ಸಾತ್ಪುಣ್ಯ ವರದಕ್ಷಿಣೆ ಕೊಟ್ಟಾಯ್ತು ನೋಡಿ ದೇವರಿಗೆ. कुटुंब पालन परां कुर्यात् हरिर्मङ्गलम्। सुमुहूर्ताः सावधाना सुलग्नाः सावधाना श्रीलक्ष्मीनारायण ध्यानाः सावधाना। ब्रह्मा वायुगिरीशेष गरुड देवेन्द्र कामो गुरुः चन्द्रार्कौ वरुणानलौ मनुयमौ वित्तेष विघ्नेश्वरौ नासत्यौ निरतिः मरुद्गणयुताः पर्जन्यमित्रादयः एकासुरपुङ्गवा प्रतिदिनं कुर्वन्तु नो मङ्गलम्। सुमुहूर्ताः सावधाना सुलग्नाः सावधाना श्रीलक्ष्मीनारायण ध्यानाः सावधाना। विश्वामित्र पराशरौर्भृगवो अगस्त्य पुलस्त्य क्रतुः श्रीमानत्रिमरीचिकौस्तु पुरः शक्तिर्वजिष्ठोऽङ्गिराः माण्डव्यो च मदग्निगौतम रथी च वल्गुसरयो श्रीगण्डकी गोमती कावेरी कपिला प्रयागविनता नेत्रावतीत्यादयः नद्य श्रीहरिपादपङ्कजमः कुर्वन्तु नो वेदान्तापि मन्त्रतन्त्रसहिता तर्कात्मदीनाङ्गणाः काव्यालङ्कृतिनीतिनाटकयुधाः शब्दाश्च नानाविधाः श्रीविष्णोर्गुणनामकीर्तनपरः कुर्वन्तु नो मङ्गलम्। सुमुहूर्ताः सावधान सुलग्नाः सावधान श्रीलक्ष्मीनारायण ध्यानाः सावधान। आदित्यादिनवग्रहाः शुभकराः मेषादयो राशयो नक्षत्राणि सयोगकाश्चित्तयास्तद्देवतास्तद्गणाः मासाब्जादिवस्तथैव दिवसाः सन्ध्यास्तदा रात्रयः सर्वे स्थावरजङ्गमा प्रतिदिनं कुर्वन्तु नो मङ्गलम्। सुमुहूर्ताः सावधान सुलग्नाः सावधान श्रीलक्ष्मीनारायण ध्यानाः सावधान। इत्येतत्परमङ्गलाष्टकमिदं श्रीराजराजेश्वरेण आख्यातं जगताम् अभीष्टफलदं सर्वाशुभध्वंसोऽत्यसौ मानवः। सुमुहूर्ताः सावधान सावधान श्रीलक्ष्मीनारायण ध्यानाः सावधान। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे ते ऐन्द्रयुगं स्मरामि। ध्रुवाद्यो ध्रुवा पृथिवी ध्रुवा पर्वता इमे ध्रुवं विश्वमिदं जगतो राजामिषामयम्। ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम्। लक्ष्मीनारायण कल्याणकाले सुलग्ना सावधाना। अश्वत्थनारायण लक्ष्मी समेत अश्वत्थनारायण विवाह लग्न सुलग्नता सिद्धिरस्ति भवन्तो ब्रुवन्तु। लक्ष्मी सहित अश्वत्थनारायण विवाह लग्न सुलग्नता सिद्धिरस्तु। उपदेशं च दुष्पते। संचतुष्पते अक्षरादयमस्मन्तपन्ताये यन्तीनो वरेयं तवर्यमासम्भवो नो सोऽयमामस्तु देवाः। ध्रुवाद्यो ध्रुवा पृथिवी ध्रुवा सपर्वरायवे ध्रुवं विश्वमिदं जगतो राजाः विशालयं सङ्कल्पसेनाः वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवं कन्यादानं कलशार्चनं पूर्वोच्चरित आचार्य संकल्प पूर्वोच्चरित एवं गुणविशेषण विशिष्टायां शुभपुण्यतिथौ अस्मदादिगुरूणां कन्यादान संकल्प कलशार्चन विठ्ठलाचार्य विठ्ठल महोदय। सुचरित एवं गुण विशेषण विशिष्टायां शुभपुण्यतिथौ अस्मदादिगुरूणां श्रीमन्मध्वाचार्याणां हृत्कमलमध्यनिवासी वासुदेवसङ्कर्षण प्रद्युम्नानिरुद्धां चतुर्मूर्त्यादि अनन्त अवतारात्मक माङ्गल्यमूर्ति श्री लक्ष्मी सहित अश्वत्थनारायण रूपी परमात्मा प्रेरणया लक्ष्मी समेत अश्वत्थनारायण रूपी परमात्मा प्रीत्यर्थं भार्गव गोत्रोत्पन्न श्रीरमण शर्मणः अपकर्षण संमितकालं ब्रह्मलोके निवाससिद्ध्यर्थं किलैः सूर्यमण्डलपर्यन्तं कृतराशेः वर्षसहस्रावसाने एकैक तिलापकर्षण क्रमेण सर्वराशि अपकर्षण संमितकालं ब्रह्मलोके निवाससिद्ध्यर्थं वृषलोमभिः ध्रुवमण्डलपर्यन्तं कृतराशेः वर्षसहस्रावसाने एकैक वृष लोमापकर्षण क्रमेण सर्वराशि अपकर्षण संमितकालं ब्रह्मलोके निवाससिद्ध्यर्थं त्रिगुणीकृत अग्निष्टोम फलावाप्त्यर्थं हिरण्यगर्भ प्रजापति प्रीत्यर्थं उभयकुल सर्वोद्दिष्ट पितॄणां సమస్త సకల ఇష్టకాత్మసిద్ధ్యర్థం సమస్త భక్త మహాజనానాం సర్వేషాం ఆయురారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం సన్మంగళావాప్త్యర్థం పుత్ర పౌత్రాది సంతతి అభివృద్ధ్యర్థం బ్రాహ్మ వివాహ విధినా ఆరంభిత యథాశక్తి అచన యథాశక్తి తాంబూలం శేఖరం భద్రం విష్ణోః ప్రీతికరప్రదం మానస్య ప్రదానేన శాంతిం ప్రయచ్చ మే గవాం అంగేషు తిష్టంతి భువనాని చతుర్దశ యస్మానస్య ప్రదానేన శాంతిం ప్రయచ్చ మే ప్రసీదతో అనేన కన్యాదాన కన్యాదానలకు సులగ్నదా సిద్ధిరస్తు ಶ್ರೀರಮಣಾಚಾರ್ಯ ಅಲ್ಲಿ ಅಮ್ಮನಿಗೊಂದು ನಮಸ್ಕಾರ ಮಾಡಿ ಬನ್ನಿ. ಮಾತೃದೇವೋ ಭವ, ಪಿತೃದೇವೋ ಭವ, ಆಚಾರ್ಯ ದೇವೋ ಭವ. ಭಾರತೀ ರಮಣ ಎದುರುಗಡೆ ಬನ್ನಿ. ಭಾರತೀ ರಮಣ, ಭಾರತೀ ರಮಣಾಚಾರ್ಯ ಅಗ್ಲ ನಮಸ್ಕಾರ ಮಾಡಬಿಡ್ಲೆ, ಆಶೀರ್ವಾದ ಅಂಬಲೆ. ಮಾತೃದೇವೋ ಭವ, ಪಿತೃದೇವೋ ಭವ, ಅಲೆ ಬಳ ಅಣ್ಣೆ ಅಣ್ಣೆ, ಪಿತೃದೇವೋ ಭವ. ಮುಹೂರ್ತಮಸ್ತಿ ಬಲೆ ಬುಡು ರಾಗಣ್ಣೆ. ಗುರುಭ್ಯೋ ನಮಃ. ಅಚ್ಚಿ ಮರ್ಯಾದೆ ಬರಡ. ಅಜ್ಜಿ ಮರ್ಯಾದೆ ಕೊಳ್ಳೆ. ಗ್ರಾಮ ದೇವರಿಗೆ ಒಂದು ದಕ್ಷಿಣೆ. ಅಲೆ ಅಲೆ. ನಮ್ಮ ಮಠದ ದಕ್ಷಿಣೆ. ಮಂಗಳಾಚಾರ್ಯ ಅಲೆ ನಮಸ್ಕಾರ ಅಂಬೇರೆ ಯಜಮಾನರು ಅನುಜ್ಞಾನ ದಾಸ್. ಹಾ ಜೋಯಿಸರೆ ಕೊಂಚ ಮೂರ್ತಗೊಳ್ಳೆ. ಅಲೆ ಅವಳು ಜೋಯಿಸರೆ ರಾಗಣ್ಣ ಜೋಯಿಸರೆ ಒಳ್ಳೆ ಪುಟ್ಟಂಗಡಿ ರಾಗಣ್ಣ ಜೋಯಿಸರೆ ಅಲೆ ದಿಕ್ಕೆ ಮೂರ್ತ ಬಲೆ. ಒಂದು ಮುಹೂರ್ತೋದಯ. ರಾಗಣ್ಣೆ ಬಲೆ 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 ಅಲೆ ಮಕ್ಕಳು ಜೋಯಿಸರೆ ಹಾಕಿ ಮುಹೂರ್ತೋದಯ ಮುಹೂರ್ತಮಸ್ತಿ. ಅದೇ ಅಜ್ಜಿ ಬಲೆ दास्यामि विष्णवे तुभ्यं ब्रह्मलोकं विभीषय विश्वम्भरः पञ्चभूताः साक्षिण्यो यत्र देवताः इमां कन्यां प्रदास्यामि पितॄणां तारणाय च कन्यातारयतो पुण्यं वर्धतां शिवा आपस्सन्तो सौमनस्यमस्तु अक्षतं चारिष्टं चास्तु दीर्घमायुः श्रेयः शान्तिः पुष्टिश्चास्तु पुण्याहं भवन्तो ब्रुवन्तो स्वस्ति भवन्तो ब्रुवन्तो सन्धिं भवन्तो ब्रुवन्तो श्रीरस्मिति भवन्तो ब्रुवन्तो. ಶ್ರೀಮದ್ರಕ್ಷಾಕ ಆಶ್ವಲಾಯನ ಸೂತ್ರಾನ್ವಿತ ಕಾಶ್ಯಪ ನಮಸ್ಕಾರ. ಶರ್ಮ ಅಹಂ ಶರ್ಮ ಅಹಂ ಸಮಸ್ತ ಪಿತॄಣಾಂ ನಿರತಿಶಯ ನಿತ್ಯಾನಂದ ಬ್ರಹ್ಮಲೋಕಾವಾಪ್ತಯೇ ಅನೇನ ವರೇಣ ಅಸ್ಯಾಂ ಕನ್ಯಾಯಾಂ ಉತ್ಪಾದಯಿಷ್ಯಮಾನ ಸಂತಸ್ಯ ಸಹಸ್ರಕೋಟಿಯು ಪ್ರಜಾನಾಂ ದ್ವಾದಶ ಅಪರಾನ್ ದ್ವಾದಶ ಪರಾನ್ ಪುರುಷಾಂ ಚ ಆತ್ಮನಶ್ಚ ಪವಿತ್ರೀಕರ್ತು ಲಕ್ಷ್ಮೀನಾರಾಯಣ ಪ್ರೀತಯೇ ಶ್ರೀಮದ್ರಕ್ಷಾಕ ಆಶ್ವಲಾಯನ ಸೂತ್ರಾನ್ವಿತ ಕಾಶ್ಯಪ ಅವಸಾರ ನೈದ್ರವ ಕನ್ಯಾಂ ಪ್ರದಾಸ್ಯಾಮಿ ಕನ್ಯಾಂ ಕನಕಸಂಪನ್ನಾಂ ಕನಕಾಭರಣೇಂದ್ರಾಂ ದಾಸ್ಯಾಮಿ ವಿಷ್ಣವೇ ತುಭ್ಯಂ ಬ್ರಹ್ಮಲೋಕಂ ವಿನೀಷಯ ವಿಶ್ವಾಂಬರ ಪಂಚಭೂತ. भूता साक्षिण्यो यत्र देवताः इमां कन्यां प्रदास्यामि पितॄणां धारणाय च कन्याधारयतो पुण्यं वर्धनां शिवापस्तन्तो सौमनस्यमस्तु अक्षतं चारिष्टं चास्तु दीर्घमायुः श्रेयः शान्तिः पुण्यश्चास्तु पुण्याः भवन्तो ब्रुवन्तो स्वस्ति भवन्तो ब्रुवन्तो वृद्धिं भवन्तो ब्रुवन्तो श्रीरस्तु भवन्तो ब्रुवन्तो भार्गवगोत्रोत्पन्न ಶ್ರೀರಮಣ ಶರ್ಮ ಶ್ರೀರಶರ್ಮ ಅಹಂ ಸಮಸ್ತ ಮಮ ಸಮಸ್ತ ಪಿತೃಗಣಾಂ ನಿರ್ದಿಶಯ ನಿತ್ಯಾನಂದ ಬ್ರಹ್ಮಲೋಕಾವಾಪ್ತಯ ಅನೇನ ವರೇಣ ಅಸ್ಯಾಂ ಕನ್ಯಾಯಾಂ ಉತ್ಪಾದಯಿಷ್ಯಮಾಣ ಸಂತತ್ಯ ದ್ವಾದಶ ಪರಾನ್ ಪುರುಷಾಂಶ್ಚ ಆತ್ಮನಶ್ಚ ಪವಿತ್ರೀಕರ್ತುಂ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ಪ್ರೀತಯೇ ಶ್ರೀಮದ್ ವೃಕ್ಷ ಶ್ರೀಮದ್ ವೃಕ್ಷ ಕಾಶ್ಮರಾಯಣ ಸೂತ್ರಾನ್ವಿತ ಕಾಶ್ಯಪ ಅವತ್ಸಾರ ನೈತೃವ ತ್ರಯಾಋಷಿ ಪ್ರವರಾನ್ವಿತ ವರುಣೋ ಧ್ರುವಂ ದೇವೋ ಬೃಹಸ್ಪತಿಃ ಧ್ರುವಂತ ಇಂದ್ರಶ್ಚಾಗ್ನಿಶ್ಚ ರಾಷ್ಟ್ರಂ ಧಾರಯತಾಂ ಧ್ರುವಂ. ಇದಂ ಕಸ್ಮ ಅದ ಕಾಮ ತೈದಂ ಕಸ್ಮಾ ಅದಾತ್ ಕಾಮಕಾಮಾಯ ಅದಾತ್ ಕಾಮೋ ದಾತ ಕಾಮ ಪ್ರತಿಗೃಹೀತ ಕಾಮಂ ಸರ್ವ ಸಮುದ್ರಮಾವಿಶ ಕಾಮೇನ ತ್ವಾ ಪ್ರತಿಗೃಹ್ಣಾಮಿ ಕಾಮೈತತ್ತೆ ವೃಷ್ಟಿರಸಿ ದ್ಯೌಸ್ತ್ವಾ ದದಾತು ಪೃಥಿವೀ ಪ್ರತಿಗೃಹ್ಣಾತು ಧರ್ಮ ಪ್ರಜಾ ಸಂಪತ್ತ್ಯರ್ಥಂ ಇಮಾಂ ಕನ್ಯಾಂ ಪ್ರತಿಗೃಹ್ಣಾಮಿ ಗೌರೀಂ ಕನ್ಯಾಂ ಇಮಾಂ ವಿಪ್ರ ಯಥಾಶಕ್ತಿ ವಿಭೂಷಿತಾಂ ಗೋತ್ರಾಯ ಶರ್ಮಣೇ ತುಭ್ಯಂ ದತ್ತಾಂ ವಿಪ್ರ ಸಮಾಶ್ರಯ ಕನ್ಯೇ ಮಮಾಗ್ರತೋ ಭೂಯಾಃ ಕನ್ಯೇ ಮೇ ಪಾರ್ಶ್ವಯೋಃ ಕನ್ಯೇ ಮೇ ಪೃಷ್ಠತೋ ಭೂಯಾಃ ಸಂತಾನಾತ್ ಮೋಕ್ಷಮಾಪ್ನುಯಾತ್ ಮಮ ವಂಶಕುಲೆ ಜಾತ ಬಾಲಿಕಾ ಪ್ರಾಪ್ತವತ್ಸಲ ತುಭ್ಯಂ ವಿಪ್ರ ಮಯಾ ದತ್ತ ಪುತ್ರಪೌತ್ರ ವಿವರ್ಧಿನಿ ಧರ್ಮೇ ಚ ಅರ್ಥೇ ಚ ಕಾಮೇ ಚ ನಾತಿ ಚರಿತವ್ಯಾ ತ್ವಯಾ ಇಯಂ ಕನ್ಯಾ ನಾತಿ ಚರಾಮಿ. ಧರ್ಮೇ ಚ ಅರ್ಥೇ ಚ ನಾತಿ ಚ ಕಾಮೇ ಚ. ಲಕ್ಷ್ಮೀ ಸಹಿತ ಮಾಂಗಲ್ಯಮೂರ್ತಿ ಶ್ರೀ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ಪ್ರೇರಣೆಯ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ಪ್ರೀತ್ಯರ್ಥಂ ಪ್ರತಿಗೃಹೀತಾಯಾಂ ಅಸ್ಯಾ ಲಿಂಬಕನ್ಯಾಂ ಕನ್ಯಾಯಾಃ ಭಾರ್ಯಾತ್ವಸಿದ್ಧಯೇ ಗೃಹ್ಯಾಗ್ನಿ ಅಶ್ವತ್ಥನಾರಾಯಣಸ್ಯ ವಿವಾಹಾಂಗ ವಿವಾಹ ಹೋಮಾಖ್ಯಂ ಕರ್ಮ ಕರಿಷ್ಯೆ. ಯಾಕಂದ್ರೆ ಭಾಗ್ಯದ ಲಕ್ಷ್ಮಿ ಸರಿಯಾಗಿ ಕೊಮರಿಯಾಗ್ನಿಂ ಅರ್ಯಮ ಸಂಗೀತ ಸ್ವಾಮಿ ಡಾಕ್ಟರ್ ಮಕ್ಕಳಿಬ್ಬರು ಎಲ್ಲಿದ್ದಾರೆ? ಡಾಕ್ಟರ್ ಮಕ್ಕಳಿಬ್ಬರು ಎಲ್ಲಿದ್ದಾರೆ? ಓಯ್, ಒಂದು ಭಾಗ್ಯದ ಲಕ್ಷ್ಮಿ ಅವರೇ ಕಕ್ಕೇರ ಡಾಕ್ಟರ್ ಸಿಸ್ಟರ್ಸ್. ಅನದ ಅರ್ಯಮಣಂನು ವಾಮದೇವು ಅರ್ಯಮಾಗ್ನಿತೃಪ್ತಪು ವಿವಾಹ ರಾಜಹೋಮೆ ವಿವಾಹಾಂಗ ರಾಜಹೋಮೇ ವಿನಿಯೋಗ ಅರ್ಯಮಣಂನು ದೇವಂ ಕನ್ಯಾ ಅಗ್ನಿಮಾಯಿಕ್ಷತ ಸ ಇಮಾಂ ದೇವೋ ಅರ್ಯಮ ಪ್ರೇತೋ ಮುಂಚಾತು ಮಾಂ ಉತ ಸ್ವಾಹ ಅರ್ಯಮಾಗ್ನಯ ಇದನ್ನ ಮಮ ಅರ್ಯಮ ಪೂಜೆಯ ಬೇಡಿಗೆ ಮಜ್ಜಿಗೆಯೊಳಗಿನ ಬೆಣ್ಣೆಯಂತೆ ಭಾಗ್ಯದ ಲಕ್ಷ್ಮೀ ಬಾರಮ್ಮ. ಅರ್ಯಮಣಂನು ದೇವಂ ಕನ್ಯಾ ಅಗ್ನಿಮಾಯಕ್ಷತ ಸ ಇಮಾಂ ದೇವೋ ಅರ್ಯಮ ಪ್ರೇತೋ ಮುಂಚಾತು ನಾಮುತ ಸ್ವಾಹ ಅರ್ಯಮ್ಣೆ ಅಗ್ನಯ ಇದನ್ನ ಮಮ ಅಮೋಹಮಸ್ಮೀತಿ ಹಿರಣ್ಯಗರ್ಭೋಗ್ನಿಃ ಅಷ್ಟಿಃ ಪರಿಣಯನೆ ವಿನಿಯೋಗಃ ಅಹಂ ಜೌರಹಂ ಪೃಥಿವೀ ತ್ವಂ ತಾಮಾಹಮೃಕ್ತ್ವಂ ತಾವೇವ ವಿವಾಹಾವಹೈ ಸಂಪ್ರಿಯೌ ರೋಜಿಷ್ಣು ಸುಮನಸ್ಯಮಾನೌ ಜೀವೇವ ಶರದಶ್ಚದಂ ಯಮಮಶ್ಮಾನಮಾರೋ ಹಾಸ್ಮೇವ ತ್ವಂ ಚಿರಾಭವ ಸಹಸ್ವಪತನಾಯತೋ ಅಪಿದಿಶ್ಯ ಪೃತನ್ಯತಃ. ರಾಣಿ ಭಾಗ್ಯ ಭೂಷಣಂನು ವಾಮದೇವೋ ಪೂಷಾಗ್ನಿಸ್ತೃಷ್ಟಪೋ ವಿವಾಹ ಪ್ರಧಾನ ರಾಜಹೋಮೇ ವಿನಿಯೋಗ ಭೂಷಣಂನು ದೇವಂ ಕನ್ಯಾ ಅಗ್ನಿಮಾಯಕ್ಷತ ಸ ಇಮಾಂ ದೇವ ಪೂಷಾ ಪ್ರೇತೋ ಮುಂಚಾತು ನಾಮುತ ಸ್ವಾಹ ಪೂಷಾಗ್ನಯ ಇದನ್ನ ಮಮ. ಶುಕ್ರವಾರ ಓಂ ಪ್ರಜಾಪತಿ ಪ್ರಜಾಪತಿ ಹಿರಣ್ಯಗರ್ಭ ಪ್ರಜಾಪತಿ ದೃಷ್ಟ ಮುಯಾನ ಚುಕ ಪುರಂದರ ವಿಠಲನ ರಾಣಿ ಅಮಸ್ಯ ಸಾತ್ವಂ ಸಾತ್ವಮಸ್ಯ ಮೋಹಂ. जौरहं पृथिवी त्वं तामाहमृक्त्वं तावेव विवाहावहै प्रजां प्रजनयावहै सम्प्रियौ रोजिष्णु सुमनस्य मानौ जीवेव शरदशतम् इममश्मानमारो हास्मे वत्वं चिराभव सहस्वप्रदनायतो अभिदिश्य प्रदन्यतः प्रजापते हिरण्यगर्भ प्रजापतये स्वाहा प्रजापतय इदन्न मम प्रजापतय इदन्न मम। सप्तपदी। ಮರುಳು ಮಾಡಿಕೊಂಡೆಯಲ್ಲ ಮಾಯಾದೇವಿ ಮರುಳು ಮಾಡಿಕೊಂಡೆಯಲ್ಲ ಈಶ ಏಕಪತಿ ಭವ ಶ್ರೀನಿವಾಸ ಸಾ ಮಾಮನು ವ್ರತಾ ಭವ ಪುತ್ರಾನ್ ನಿಂದಾವಹೈ ಬಹೂಂತೆ ಸಂತು ಜನನಷ್ಟಯಃ ಊರ್ಜೆ ದ್ವಿಪತಿ ಭವ ಸಾ ಮಾಮನು ವ್ರತಾ ಭವ ಪುತ್ರಾನ್ ನಿಂದಾವಹೈ ಬಹೂಂತೆ ಸಂತು ಜನನಷ್ಟಯಃ ರಾಯಸ್ಪೋಷಾಯ ತ್ರಿಪತಿ ಭವ ಸಾ ಮಾಮನು ವ್ರತಾ ಭವ ಪುತ್ರಾನ್ ನಿಂದಾವಹೈ ಬಹೂಂತೆ ಸಂತು ಜನನಷ್ಟಯಃ ಮಾಯೋ ಭವ್ಯಾಯ ಚತುಷ್ಪದೇ ಭವ ಸಾ ಮಾಮನು ವ್ರತಾ ಭವ ಪುತ್ರಾನ್ ನಿಂದಾವಹೈ ಬಹೂಂತೆ ಸಂತು ಜನನಷ್ಟಯಃ ಪ್ರಜಾಭ್ಯಃ ಪಂಚಪದಿ ಭವ ಸಾ ಮಾಮನು ವ್ರತಾ ಭವ ಪುತ್ರಾನ್ ನಿಂದಾವಹೈ ಬಹೂಂತೆ ಸಂತು ಜನನಷ್ಟಯಃ ಋತುಭ್ಯಃ ಷಟ್ಪದಿ ಭವ ಪೂರ್ವಸ್ಥಾಪಿತ ಉದಕ್ ಕಲಶೋದಕೇನ ಓಂ ಶಾಂತಿರಸ್ತು. ಮರುಳು ಮಾಡಿಕೊಂಡೆಯಲ್ಲ ಮಾಯಾದೇವಿಯೇ ಮಕ್ಕಳ ಪಡೆದರೆ ನಿನ್ನ ಚೊಕ್ಕತನವು ಪೋಪುದೆಂದು ಪೊಕ್ಕುಳೊಳು ಓಂ ಶಾಂತಿರಸ್ತು ಪುಷ್ಟಿರಸ್ತು ತುಷ್ಟಿರಸ್ತು ವೃದ್ಧಿರಸ್ತು ಅವಿಘ್ನಮಸ್ತು ಆಯುಷ್ಯಮಸ್ತು ಆರೋಗ್ಯಮಸ್ತು ಶಿವಂ ಕರ್ಮಾಸ್ತು ಕರ್ಮ ಸಮೃದ್ಧಿರಸ್ತು ಧರ್ಮ ಸಮೃದ್ಧಿರಸ್ತು ವೇದ ಸಮೃದ್ಧಿರಸ್ತು ಶಾಸ್ತ್ರ ಸಮೃದ್ಧಿರಸ್ತು ಪುತ್ರ ಸಮೃದ್ಧಿರಸ್ತು ಧನಧಾನ್ಯ ಸಮೃದ್ಧಿರಸ್ತು ಉತ್ತರೋತ್ತರಂ ಹರ ಹರ ಅಭಿವೃದ್ಧಿರಸ್ತು ಇಷ್ಟ ಸಂಪದಸ್ತು. ಮಾಡಿಕೊಂಡೆಯಲ್ಲ ಮಾಯಾದೇವಿ ಜೀವಪತ್ನಿ ಪ್ರಜಾಂ ವಿಂದೇಯ ಮಾಡಿಕೊಂಡೆಯಲ್ಲ ಮಾಯಾದೇವಿಯೇ ಜೀವಪತ್ನಿ ಪ್ರಜಾಂ ವಿಂದೇಯ ಮಾಯಾದೇವಿಯೇ ಏನು ಧನ್ಯಳೋ ಲಕುಮಿ ಎಂಥ ಮಾನ್ಯಳೋ ಸಾನುರಾಗ ಧ್ರುವ ಪೃಥ್ವೀ ಧ್ರುವ ಸತ್ಪರ್ವಾತ ಇಮೆ ಧ್ರುವಂ ವಿಶ್ವಮಿದಂ ಜಗದ್ಧ್ರುವೋ ರಾಜ ಆಮಿಷಾ ವಯಂ ಧ್ರುವಂತೆ ರಾಜ ವರುಣೋ ಧ್ರುವಂ ದೇವೋ ಬೃಹಸ್ಪತಿ ಶ್ರೀನಿವಾಸ ಲಕುಮಿ ಎಂಥ ಛತ್ರ ಚಾಮರ ವ್ಯಸನ ಮಾಂಗಲ್ಯ ಸೂತ್ರಧಾರಣ ಕಾಲಃ ಸುಮುಹೂರ್ತೋಸ್ತು. ಪದಲ್ಲಿ ನಿಂತು ಛತ್ರ ಚಾಮರ ವ್ಯಸನ ಪರ್ಯಂಕ ಪಾತ್ರ ರೂಪದಲ್ಲಿ ನಿಂತು ಚರಿತನಾದ ಹರಿಯ ನಿತ್ಯ ಸೇವೆ ಮಾಡುತ್ತಿಹಳೋ ಏನು ಧನ್ಯಳೋ ಲಕುಮಿ ಎಂಥ ಮಾ ಸರ್ವಸ್ಥಳದಿ ವ್ಯಾಪ್ತನಾದ ಬ್ರಹ್ಮಾಂಡಂ ವರಮಂದಿರಂ ಸುರಗಣಾಃ ಯಸ್ಯ ಪ್ರಭೋ ಸೇವಕಾಃ ಸತ್ರೈಲೋಕ್ಯ ಕುಟುಂಬ ಪಾಲನ ಪರ ಕುರ್ಯಾತ್ ಹರಿರ್ಮಂಗಲಂ ಸುಮುಹೂರ್ತ ಸಾವಧಾನ ಸುಲಗ್ನಾ ಸಾವಧಾನ ಬ್ರಹ್ಮ ವಾಯು ಗಿರೀಶ ಶೇಷ ಗರುಡ ದೇವೇಂದ್ರ ಕಾಮೋ ಓಂ ಶ್ರೀ ವರ್ಚಸ್ವಮಾಯುಷ್ಯಮಾಯುಷ್ಯಮಾರೋಗ್ಯಮಾವಿಧಾಕ್ಷೋಪಮಾನಂ ಮಹೀಯತೆ ಧಾನ್ಯಂ ಧನಂ ಪಶುಂ ಬಹುಪುತ್ರಲಾಭಂ ಶತಸಂವತ್ಸರಂ ದೀರ್ಘಮಾಯುಃ ಯೈವತ್ತಂ ಭಾವ್ಯೌ ವಿಶ್ವಮಾಯುರ್ವಿಷ್ಣುದಂ ಕ್ರೀಡन्तौ ಪುತ್ರೈರ್ನತ್ರೋಭಿರ್ಮೋದಾಮಾನೌ ಸ್ವೆ ಗೃಹೆ. ಓಂ ಶ್ರೀ ಸರಸ್ವತಿ ನಿಧಿಂ ಧುನಿಮೇತೋರರಂನಾಥ್ ಸಹೋ ದೇವಿ ಮನೋಹರಂ ಬಹುಪ್ರಿಯೇ ಪ್ರಜಾಯ ಪ್ರಜಾಯಾತಂ ಹಿರಣ್ಯಂ ಹಿರಣ್ಯಯಂ ಸಹಸ್ರವರ್ಷಂ ಶತಂ ದೀರ್ಘಮಾಯುಃ ಶ್ರೀಮನೋಹೃದಯಂ ಪುತ್ರತಿಷ್ಠಾ ಅಹೇ ಶ್ರಿಯೇ ಪಿನ್ವತಿ ಜಾಯಮಾನೆ ಸರ್ವೇ ಗ್ರಹ ಗೃಹ ನಿವರ್ತನಂ ಏಕಾದಶ ಫಲಂ ದೀರ್ಘಮಾಯುಃ. श्रीवर्चस्वमायुष्यमारोग्यमाभिधाक्षोपमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इहैव भाव्यौष्णं विश्वमायुर्वेष्टं क्रीडन्तो पुत्रे वस्त्रोभिर्मोदमानौ माङ्गल्यं माङ्गल्यं तन्तुनानेन जगज्जीवन हेतुना कंठे पत्तानि सुभगे संजीव शरदक्षदां माङ्गल्यधारणकालः सुमुहूर्तोऽस्मिन् भवन्तो ब्रुवन्तो माङ्गल्यधारणकालः सुमुहूर्तोऽस्तु। ॐ अविभवा भव वर्षाणि ॐ अविभवा भव वर्षाणि शतं स आग्रन्त सुव्रत तेजस्वी च बृहस्वी च धर्मपत्नी पतिव्रत जमुः जनयत्रहु पुत्राणि मा च दुःखं लभेत क्वचित्। ॐ भर्ता ते सोमपा नित्यं भवेत् धर्मपरायणाः अष्टपुत्रैः मया पुत्र पत्न्या प्रजापति संजीव शरदक्षतम्। ॐ ध्रुवाद्यो ध्रुवा पृथिवे ध्रुवा सत्पर्वता इमे ध्रुवं विश्वमिदं जगद्ध्रुवो राजा आमिषा वयं ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतेः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम्। ॐ श्रिये जातश्रियाय श्रियं वयो ददाति श्रियं वसाना अमृतत्वमायन् सत्यासा विदामि तत्र श्रिये वैनं तच्छ्रियामा ददाति भुजावषकृत्यं सर्वत्रैस्तद्धीयते प्रजया पशुभिर्य एवं वेद। ಉಡುಗೊರೆ ಕಾಣಿಕೆ ಅಂತ ಅರ್ಥ. ದೇವರಿಗೆ ಉಡುಗೊರೆ ಕೊಡೋದಲ್ಲ, ದೇವರಿಗೆ ಕಾಣಿಕೆ ಕೊಡುವುದು. ದೇವರಿಗೆ ಕಾಣಿಕೆ ಕೊಟ್ಟು ನಮಸ್ಕಾರ ಮಾಡಿ ಮಂತ್ರಾಕ್ಷತೆ ಹಾಕಿಕೊಂಡು ಹೋಗಿ. ಪೂಜೆ ಆದ ಮೇಲೆ ಭೋಜನ ಪ್ರಸಾದಕ್ಕೆ ಸಿದ್ಧರಾಗುವುದು. ಪೂಜೆ ಆಗೋದ್ರೊಳಗೆ ಕಾಲು ಗಂಟೆಯಲ್ಲಿ ನಿಮ್ಮ ಉಡುಗೊರೆಯನ್ನು ಮಾಡಬಹುದು. ಒತ್ತಾಯ ಇಲ್ಲ, ಮಾಡಿದರೆ ನಿಮಗೆಲ್ಲ ವಿಧದ ಸಂಪತ್ತುಗಳನ್ನು ಸಿಗಲಿದೆ. ಆಯುಷ್ಯ, ಆರೋಗ್ಯ, ಸಂತಾನ ಸಂಪತ್ತೆಲ್ಲ ಸಿಗಲಿದೆ. ಎಲ್ಲರೂ ಉಡುಗೊರೆ ಮಾಡಿ ಅಶ್ವತ್ಥಕ್ಕೆ ಪ್ರದಕ್ಷಿಣೆ ಬಂದು ನಮಸ್ಕಾರ ಮಾಡಿ ನಮಸ್ಕಾರ ಮಾಡಿ ಬರ್ಬೋದು ಎಲ್ಲರೂ. ಆದಷ್ಟು ನಿಧಾನವಾಗಿ ಸರದಿಯಂತೆ ಬನ್ನಿ, ಎಲ್ಲರಿಗೂ ಅವಕಾಶ ಉಂಟು, ಯಾರೂ ವಂಚಿತರಲ್ಲ. ದಯವಿಟ್ಟು. ವಯಂ ಭಗಂ ಮಿತ್ರಮತೀತಿಂ ದಕ್ಷಾಮಸ್ತ್ರಿದಂ ಅರ್ಯಮಣಂ ವರುಣಂ ಸೋಮಾಮಶ್ವಿನಾ ಸರಸ್ವತೀನ ಸುಭಗ ಮಯಸ್ಕರತ್ ಆರತಾಯತೆ ಘೃತಂ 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 ವೃಷಭವಕ್ಷಿ ಹವ್ಯಾಂ. ಓಂ ದೇವಸ್ಯ ತ್ವಾ ಸವಿದುಃಪ್ರಸವೇ ಅಶ್ವಿನೋರ್ ಬಾಹುಭ್ಯಾಂ ಪುಷ್ಣೋ ಹಸ್ತಾಭ್ಯಾಂ. ಓಂ ಮಧುಮಾತಾ ಆರತಾಯತೆ ಮಧುಕ್ಷರಂತಿ ಸಿಂಧು ವೆಂಕಟೇಶ ವಾಸುದೇವೋ ಜನಾರ್ದನ ಪದ್ಮನಾಭೋ. ಗೋವಿಂದೋ ಗೋವಿಂದ. ಗೋವಿಂದಾನಿ ಗೋವಿಂದ. ಓಂ ಧ್ರುವಾದ್ಯೋ ಧ್ರುವ ಪೃಥಿವಿ ಧ್ರುವ ಸಪರ್ವತ. ಜಯ ಬಂದ ಹೇ ನೀಲಾಂಗ ನಮೋ ತುಂಗ ಲಕ್ಷ್ಮೀಕಾಂತ. ಜಯ ಬಂದ ಹೇ ನೀಲಾಂಗ ನಮೋ ತುಂಗ ಲಕ್ಷ್ಮೀಕಾಂತ ಸದಾ ಭಕ್ತ ಸಂಗ ವಿಠಲ ವೇಣುಗಾನಲೋಲ ದಯಾಶೀಲ ಹೇ ಗೋಪಾಲ. ತಿರುಗಿ.